प्यारे बच्चों, मैं आपकी सुविधा के लिए कक्षा 10वीं संस्कृत का पूरे प्रश्न पत्र का हल भेज रही हूँ। आप सभी इसको याद कर लें। बालके इत्यस्मिन् पदे सप्तमी विभक्तिः अस्ति। लतया इत्यस्मिन् पदे एकवचनम् अस्ति। अस्मद् शब्दस्य रूपम् अहम् अस्ति। युष्मद् शब्दरूपे षष्ठी विभक्तेः एकवचने तव रूपम् अस्ति। सदाचारः एव परमो धर्मः वाक्ये एव अव्ययम् अस्ति। तत्र एकः विद्यालयः अस्ति वाक्ये तत्र अव्ययम् अस्ति। वदसि पदे लट्लकारः। अस्ति पदे प्रथमपुरुषः। गच्छति पदे गम धातुः। लोट्लकारस्य रूपं लिखतु। प्रहारः पदे प्र उपसर्गः। अपवादः इति पदे अप उपसर्गः। विद्यालयः इत्यस्मिन् पदे दीर्घसन्धिः अस्ति आम्। मनोरथः पदे व्यञ्जनसन्धिः नहीं है इसमें। जगदीशः पदे व्यञ्जनसन्धि न अस्ति, इसमें व्यंजन संधि है, न होगा। राजपुत्र पदे तत्पुरुष समासः अस्ति आम्। यथाशक्ति पदे अव्ययी भाव समासः अस्ति आम्। पंचवटी पदे द्वंद्व समासः अस्ति न, इसमें द्विगु समास है। युग्म मेलनं कुरुत गत्वा पदे क्त्वा प्रत्ययः। तुमुन् हसितुम्। आदाय ल्यप् प्रत्यय। सलिलं नीरम। पवनः वायुः। सुकरम का दुर्वहम्। एक पदेन उत्तरं लिखत। अस्तमये पदस्य विलोम पदम्। उदये कृषकायः अभियुक्तः। चौरः आरक्षी। वाची अवक्रता भवेत्। बालकः वीरः पदे विशेष्य अस्ति बालकः। क्रुद्धः सिंहः पदे विशेषण पदं क्रुद्धः। एक वाक्यानुत्तरं। चातकः किमर्थं मानी कथ्यते। चातकः पिपासितः म्रियते वा पुरन्दरं याचते अतएव मानी कथ्यते। अन्ते प्रकृतिमाता प्रविश्य सर्वप्रथमं किं वदति। अन्ते प्रकृतिमाता प्रविश्य वदति यूयं सर्वे प्राणिनः एव मे सन्ततयः। कथं मिथं कलहं कुरुतः। सर्वे वन्यजीवाः अन्योन्याश्रिताः। प्राणेभ्योऽपि कः रक्षणीयः। प्राणेभ्योऽपि सदाचारः रक्षणीयः। अस्माकं पर्यावरणे किं किं दूषितम् अस्ति। अस्माकं पर्यावरणे वायुमण्डलं, जलं, भक्ष्यं, धरातलं सर्वं च दूषितम् अस्ति। जनः किमर्थं पदातिः गच्छति। जनः अर्थकार्येण पीडितः अतः बस् यानं विहाय पदातिः गच्छति। अर्थकार्येण मतलब गरीबी से, अर्थ की कमी से। बुद्धिमती शृगालं किम् उक्तवती। बुद्धिमती शृगालम् उक्तवती रे धूर्त त्वया मह्यं पुरा व्याघ्रत्रयं दत्तं। विश्वास्य अपि अद्य एकम् आनीय कथं यासि इति अधुना वद। सुरभि इन्द्रस्य प्रश्नस्य किम् उत्तरं ददाति। सुरभि इन्द्रस्य प्रश्नस्य उत्तरं ददाति यत् भो वासव, पुत्रस्य दैन्यं दृष्ट्वा अहं रोदिमि। मीनः कदा दीनां गतिं प्राप्नोति। यदा सरः संकोचम् अंचति तदा मीनः दीनां गतिं प्राप्नोति। कुशलव्योः वंशस्य कर्ता कः। कुशलव्योः वंशस्य कर्ता भगवान् सहस्रदीधिति। सहस्रदीधिति मतलब सूर्यः। भूकंपस्य केंद्रबिंदुः कः जनपदः आसीत्। भूकंपस्य केंद्रबिंदुः
कच्छ जनपदः आसीत्। इसके बाद है प्रश्न 11। प्रश्न निर्माणं कुरुत। व्याघ्रं दृष्ट्वा धूर्तः शृगालः अवदत्। जिसका प्रश्न बनाना है, जिस शब्द का, उसमें कौन सी विभक्ति वचन है, उसी के अनुसार हम प्रश्नवाचक शब्द लिखेंगे। व्याघ्रं दृष्ट्वा धूर्तः शृगालः अवदत्। कं दृष्ट्वा धूर्तः शृगालः अवदत्। इसके बाद प्रश्नवाचक का चिन्ह। त्वं मानुषात् बिभेषि। त्वं कस्मात् बिभेषि। मानुषात् है तो पंचमी का कस्मात् हो जाएगा। सर्वे प्रकृति मातरम प्रणमन्ति। प्रकृति मातरम स्त्रीलिंग में है तो काम होगा। सर्वे काम प्रणमन्ति। किम शब्द का स्त्रीलिंग और द्वितीय विभक्ति एक वचन। अधोलिखित वाक्यानि कः कं प्रति कथयति। वयस्य अपूर्वं खलु नामधेयम्। रामः विदूषकं प्रति कथयति। जानाम्यहं तस्य नामधेयम्। कुशः रामं प्रति कथयति। यदि अहं कृष्णवर्णः तर्हि त्वं किं गौराङ्गम्। काकः पिकं प्रति कथयति। प्रश्नपत्रे समागतान् श्लोकान् विहाय पाठ्यपुस्तकात् एकं श्लोकं लिखत। सुभाषित श्लोक लिखेंगे जो आपके प्रश्न पत्र में नहीं आया है। अधोलिखितेषु अशुद्धकारक वाक्यानां शुद्धं कुरुत। वृक्षस्य पत्रं पतति। वृक्षात् पत्रं पतति। अलग होने में पंचमी होता है। माता बालकं दुग्धं ददाति। माता बालकाय दुग्धं ददाति। श्री गुरुं नमः। नमः योगे चतुर्थी विभक्ति, तो गुरु में चतुर्थी विभक्ति हो जाएगी। श्री गुरवे नमः। रिक्त स्थान पूर्ति। काकः मेध्या मेध्य भक्षकः। दूसरा, पिकः परभृतम् अपि कथ्यते। तीसरा, तत्र राजसिंहानां राजपुत्रः वसति स्म। फिर चौथा है, भूकंपित समये बहिर्गमनमेव उचितं भवति। अधोलिखितानि वाक्यानि घटनाक्रमानुसारेण योजयत। इसमें कहानी में जो भी घटना सबसे पहले हुई है उस वाक्य को पहले लिखना है। तो सबसे पहले हम लिखेंगे, कश्चित् कृषिकः बलिवर्दाभ्यां क्षेत्रकर्षणं कुर्वन् आसीत्। उसके बाद तयोः बलिवर्दयोः एकः शरीरेण दुर्बलः जवेन गन्तुम् अशक्तः आसीत्। फिर अतः कृषिकः तं दुर्बलं वृषभं तोदनेन नुदन् अवर्तत। सबसे अंत में, सः ऋषभं हलम् ऊढ्वा गन्तुम् अशक्तः क्षेत्रे पपात। प्रश्न 17, वाच्य परिवर्तनं कुरुत। अहं जलं पिबामि, इसको कर्मवाच्य में परिवर्तित करना है। मया जलं पीयते। फिर है, त्वया पुस्तकं पठ्यते, इसको कर्तृवाच्य में बदलना है। त्वं पुस्तकं पठसि। तीसरा है, सः गच्छति, इसको भाववाच्य में परिवर्तित करना है। तेन गम्यते। फिर है, गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृत भाषायां लिखत। सा कुत्र व्याघ्रं ददर्श। सा गहनकानने व्याघ्रं ददर्श। केन उपेता पितुर्गृहं प्रति चलिता। पुत्रद्वयोपेता पितुर्गृहं प्रति चलिता। किमर्थं कलहं कुरुथ। व्याघ्रभक्षणाय कलहं कुरुथः। अथवा का, दैवः प्रकोपो नाम कः। दैवः प्रकोपो नाम भूकंपः। बहुभूमिभवनं किं न करणीयम्।
भूकम्परहस्यज्ञाः कथयन्ति यत् बहुभूमिकभवननिर्माणं न करणीयम्। तटबन्धं निर्माय किं न करणीयं? तटबन्धनिर्माय बृहन्मात्रं नदीजलमपि न एकस्मिन् पुञ्जीकरणीयम्। पद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। अस्माभिः कीदृशः वृक्षः सेवितव्यः? अस्माभिः महावृक्षः सेवितव्यः। महावृक्षः कीदृशं भवति? महावृक्षः फलच्छाया समन्वितः भवति। दैवात् किं न अस्ति? दैवात् फलं न अस्ति। अथवा का पहला प्रश्न, विद्याधनं कः यच्छति? विद्याधनं पिता यच्छति। दूसरा, बाल्ये महत् किं? बाल्ये विद्याधनं महत्। पुत्रः विद्यां प्राप्य किम् अनुभवति? इसका उत्तर होगा पुत्रः विद्यां प्राप्य कृतज्ञता अनुभवति। प्रश्न 20, नाट्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। पहले वाला, त्वं कर्कशध्वनिना वातावरणं कथं करोषि? इसका उत्तर होगा त्वं कर्कशध्वनिना वातावरणम् आकुलीकरोषि। मेध्यामेध्यभक्षकः कः? मेध्यामेध्यभक्षकः काकः। ये रिक्त स्थान में भी आया हुआ है। काकः कदा दशेत? इसका उत्तर होगा अनृतं वदसि चेत काकः दशेत। अथवा का नाट्यांश, विदूषकेन सह कौ प्रविशतः? विदूषकेन सह कुशलवौ प्रविशतः। हृदयग्राही कः? हृदयग्राही स्पर्शः। सव्यवधानं कस्मै न भवति? सव्यवधानं चारित्र्यलोपाय न भवति। अपठित गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। सगरः कस्य वंशस्य राजा आसीत्? सगरः सूर्यवंशस्य राजा आसीत्। अश्वमेधयागं कः कृतवान्? अश्वमेधयागं सगरः कृतवान्। देवेन्द्रः किं चिन्तितवान्? देवेन्द्रः यागस्य विघ्नं कर्तुं मार्गं चिन्तितवान्। देवेन्द्रः अश्वं गृहीत्वा कुत्र स्थापितवान्? देवेन्द्रः अश्वं गृहीत्वा पाताललोके कपिलमुनेः पुरतः स्थापितवान्। इसके बाद है, स्वविद्यालयस्य प्राचार्यस्य कृते 5 दिवसस्य अवकाशार्थं प्रार्थनापत्रं लिखत। अथवा स्वभ्रातुः जन्मदिवसोत्सवस्य कृते स्वमित्राय आमंत्रणं पत्रं लिखत। दोनों पत्र में से एक लिखना है। इसके बाद संस्कृत भाषा में निबंध है। मम प्रिय कविः पुस्तकं संस्कृत भाषायां महत्वं पर्यावरणम्। आपको कम से कम 200 शब्दों का निबंध लिखना चाहिए, जो 1.5 पेज का 2 पेज का होगा, और अच्छे पॉइंट बना करके लिखे तो और अच्छा है। वाक्यों की शुद्धि का ध्यान रखें। जयतु संस्कृतम, जयतु भारतम।